आतिथ्य बाल्यम जगदाम्बदेत्वम् उपेत्य पौगंडवयो मनोज्ञम् उपेक्ष्य वल्सावनमुल्सवेन प्रावर्तथा गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयम् मरुत्पुराधीश तव प्रवृत्ति गोत्रा परित्राण कृतेव तीर्णस्तदेव देवारभथास्तदायल् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष चरन् सुखेन श्रीदामनाम्नः स्वसखस्य वाचा मोदादगाधेनुककाननं त्वम् उत्तालतालीनिवगे त्वदुक्र्या बलेन धूतेऽथ बलेन दोर्भ्यां मृदुःखरश्चाभ्यपतल्पुरस्ताल् फलोत्करो धेनुकदानवोऽपि समुद्यतो धैनुकबालनेकं कथं वधं धैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीघतस्त्वम् तदीयभृत्यानपि जम्बुकत्वेनोपागतानग्रजसंयुतस्त्वम् जम्बूफलानीव तदा निरास्थस्तालेषु खेलन् भगवन् निरास्थ विनिघ्नति त्वय्यथ जम्बुगौघौ सनामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुगनामधेयं श्रुतिप्रसिद्धं व्यधितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वम् सत्यं फलं जातमिहेतिघासि बालैः समं तालफलान्यभुङ्क्थाः मधुद्रवसृन्दि बृहन्ति तानि फलानि मेदोभरभृन्दि भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागाः खलु बालकैस्त्वम् हतो हतो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगाल्।